पुंश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं नमो भगवते पुरुषाय तुभ्यं। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरं। सर्वेषां शुभसायं नमांसि। अस्तु, किञ्चित् वाक्यद्वयं पृष्ठतः तत् उक्त्वा अनन्तरम् गच्छामः। इदानीम् उभावपि विदूषकः राजा प्रमदवनं प्रविशतः। सः विदूषकः वदति, वसन्तः किलयिताभिः पवनचलिताभिः पल्लवाङ्गुलीभिः त्वरयतीव भवन्तम् एतत् प्रमदवनं प्रविश इति। कथमस्ति प्रमदवनं? वसन्तः, तत्र वसन्त मासः, इदानीं वसन्तः has been personified. वसन्तः किल एताभिः पवनचलिताभिः पल्लवाङ्गुलीभिः, as if he is welcoming you through the finger like shoots or sprouts. भवन्तम् एतत् प्रमदवनं प्रविश इति वदति। तदा महाराजः वदति, स्पर्शं निरूप्य सः यदा पल्लवाङ्गुलीभिः पवनचलिताभिः, पवन, that means अतः सः किं करोति? स्पर्शं निरूप्य, he is enacting as if he has been very much cajoled or pacified. अभिजातः किल वसन्तः, this वसन्तः, एषः वसन्तः अत्यंत पंडितः चतुरः। किमर्थं? पश्य सखे पश्य इति वदति। आमत्तानां श्रवणसुभगैः पूजितैः कोकिलानां सानुक्रोशं मनसिजरुजः सह्यतां पृच्छतेव अंगे चूत प्रसव सुरभिर्दक्षिणो मारुतो मे सान्द्र स्पर्श करतलैव व्यापृतो माधवेन। एतस्य अन्वयम् उक्तवती इति मन्ये। अस्तु, चिन्ता नास्ति, पुनरेकवारं पठित्वा अन्वयं वदामि। मन्दाक्रान्तवृत्तमिदं कालिदासस्य बहु प्रिय छन्दः। आमत्तानां श्रवणसुभगैः पूजितैः कोकिलानां सानुक्रोशं मनसिजरुजः सह्यतां पृच्छतेव अंगे चूत प्रसव सुरभिर्दक्षिणो मारुतो मे सान्द्र स्पर्शः करतलैव व्यापृतो माधवेन। आमत्तानां प्रथमपदम्, आमत्तानां कोकिलानां श्रवणसुभगैः पूजितैः मनसिजरुजः सह्यतां सानुक्रोशं पृच्छत इव। तद् एकवाक्यं भवति। तदा अर्थः सुलभः भवति, अर्थावगमनं सुलभं भवति। अनन्तरं द्वितीयपदे माधवेन चूत प्रसव सुरभिः दक्षिणो मारुतः। पुनः वदामि, द्वितीयार्धे माधवेन चूत प्रसव सुरभिः दक्षिणो मारुतः सान्द्र स्पर्शः करतल इव मे अंगे व्यापृतः। ये वाक्यद्वयं। प्रथमार्धे कोकिलानां कूजनं कथमस्ति इति, द्वितीयं दक्षिणदिशातः
आगच्छन् मलयमारुतः कथमस्ति इति तत्र वाक्यद्वयम् अस्ति। इदानीम् अर्थं पश्यामः। एकवारम् आङ्ग्लानुवादं पठामि, अनन्तरं पुनः प्रत्येकपदानां। सः महाराजः वसन्तविषये, यतः वसन्तः ऋतु राजाः खलु, एषः अपि राजा, सः सखा इव कथं महाराजस्य सत्कारं करोति तस्मिन् प्रमदवने इति। That this spring is very noble indeed, because compassionately asking me, as it were, by the notes of intoxicated cuckoos, agreeable to the ear, how I bear the anguish of love. That is the first part. The southern wind, fragrant with mango blossoms and of agreeable touch, has been employed by the spring to pass along my body like the palm of the hand, like a palm. अस्तु, इदानीम् अत्र पश्यामः। आमत्तानां कोकिलानां श्रवणसुभगैः पूजितैः। कोकिलाः पक्षिणः, कोकिलः पिकः इत्यपि तस्य अन्यपदं। कोकिलानां श्रवणसुभगैः पूजितैः। कीदृशानां कोकिलानाम्? आमत्तानां। कथं ते मत्ताः कोकिलाः? चूतरसं पीत्वा पीत्वा तेषाम् अतीव प्रियं तत्। चूत इत्युक्ते आम्र, मैंगो, द फ्रेश ब्लॉसम्ड मैंगो ट्रीज, दे आर द फेवरेट ऑफ कुकू बर्ड्स, कोकिलास्। तत् पीत्वा, तत्रत्य मकरन्दं पीत्वा ते मत्ताः। कोकिलानां श्रवणसुभगैः पूजितैः। कोकिलाः पञ्चमस्वरे गायन्ति इति अस्ति तत्। श्रवणसुभगैः, अतीव श्रवणमधुरं मनोहरम् अस्ति, पूजितैः। कथं महाराजस्य कोकिलानां कूजनं श्रुत्वा सः किं चिन्तयति? मनसिजरुजः सानुक्रोशं, मनसिजरुजः सह्यतां सानुक्रोशं पृच्छतैव। मनसिजरुजः, मनसिजः इत्युक्ते कः? मन्मथः। ऋक् रुजः, इदानीं सः कामव्यथा, कामपीडितः। इदानीम् इत्युक्ते प्रेमरोगी सः। ऋक् इत्युक्ते रोग, किमपि अस्वास्थ्यं सूचयति। मनसिजरुजः सानुक्रोशम्, अनुक्रोश इत्युक्ते दया, अनुकम्पा। सानुक्रोशं, दयया सह अथवा अनुकम्पया सह, सानुक्रोशम् अतीव वात्सल्येन। मनसिजरुजः सह्यतां पृच्छतैव। सह्यता इत्युक्ते that can you bear this, that can you tolerate this, एवं पृच्छतैव इत्युक्ते कामव्यथायाः भवतः सोढुं शक्तिः अस्ति वा इति पृच्छन्तः सन्ति कोकिलाः, तथा इव इति अत्र उपमालङ्कारः। मत्तकोकिलाः अत्यन्तं मधुरं कूजन्ति। तेषां कूजनं कथमस्ति इत्युक्ते विरहपीडितस्य महाराजस्य स्वास्थ्यं अथवा तस्य विरहावस्थां पृच्छतैव। कथमस्ति, एतत् सोढुं शक्यते वा? आर् यु एबल् टु बेर् दिस् pangs of separation? एवम्। अनन्तरं दक्षिणः मारुतः, this Malaya Maruta has been very प्रायः सर्वे कवयः तेषां काव्येषु मलय मारुत विषये उल्लेखं कुर्वन्ति एव। मलय पर्वतः स्टार्टिंग फ्रॉम Mangalore till Kerala, that side, the same belt the later which extends to Sahyadri, but the peaks, it said that these are more higher peaks here. And tatra Malaya Marutasya vaishishtyam kim ityukte, vayamapi yada Kerala tatra gacchamaha प्रायः अनुभूतवन्तः। तत्र विशेष औषधीय सस्यानि बहु सन्ति। तत्र मरीचिका, एला,
लवंग सर्वं प्रायः तत्रैव। अतः तत्र वायुः यदा तस्याः दिशायाः वहति तेन सहैव तत् सुगन्धमपि स्वीकृत्य एव आगच्छति। मलयमारुतः सर्वदा तत्र चन्दनवृक्षाः सन्ति इत्यपि कुत्रचित् तथा अस्ति। मलयमारुतः श्रीगन्ध लेपं वायुना सह स्वीकृत्य एव आगच्छति इति। च्यूतप्रसवः अत्र आम्र। वयं पत्तने ये नगरे स्मः अस्माकं प्रायः एतत् वयं न अनुभूतवन्तः तथा, किन्तु प्रवासगमनसमये वा तत् वयं अनुभूतवन्तः। ये तस्मिन्नेव प्रदेशे सन्ति तेषां तु अतीव सुलभतया ते वायुः कथं सुगन्धितं भवति सुरभितं भवति इति तेषां बहु सुलभं भवति। अत्र दक्षिणः मारुतः दक्षिणदिशातः आगच्छन् मरुत् वायुः कथमस्ति सः सान्द्रस्पर्शः। सान्द्र इत्युक्ते अत्यन्त स्निग्धः घनः। Actually Sandra it has the meaning of dense or atra intimate, very intimate. Sparshaha marutaha me ange karatalaiva vyapratah madhavena madhavaha ityukte vasantena me ange mama dehe करतल इव व्यापृतः। तस्य स्पर्शः कथमस्ति मलयमारुतस्य स्पर्शं कथमस्ति इत्युक्ते वसन्तः एव स्व करतल इस् द पाम् एवं स्पर्शेन एतस्य अत्र कालिदासः मानसिक न मनो वैद्यः अपि। प्रायः रुग्णानां किं भवति तेषां मनोरोगः अस्य तु मानसिकव्यथा महाराजस्य। यः कोऽपि दैहिकव्यथा वा भवतु मानसिकव्यथा वा भवतु वैद्यस्य सान्त्ववचनैः कदाचित् किञ्चित् कालं तेन सह उपविश्य वार्तालापं करोति चेत् सः वदति चिन्ता मास्तु एवं वदति चेत् तदा एव अर्ध रोगः तद् सः गुणमुखः भवति। इदानीं तु तत् कष्टमेव। इदानीन्तन परिस्थितौ इदानीन्तन इत्युक्ते केवलम् अद्यतन न वदामि, इदानीन्तन वैद्यानां तादृश समयस्य तद् न भवति इति। किन्तु कदा सामान्यतः वैद्येन सह सम्भाषणं कृत्वा एव अर्धरोगः अपगच्छति। अनन्तरं सान्द्रस्पर्शः कदाचित् किं करोति सः नाडी परीक्षा कृते वा एवं केवलम् एवं करोति चिन्ता मास्तु इति एवं करोति, तेन बहु समाधानं भवति मनसः। अत्र महाराजः प्रेमरोगी अस्ति। रुग्णस्य करतलस्पर्शः अतीव सन्तोष इत्युक्ते समाधानकरः, सन्तोषस्य अपेक्षया अत्यन्त सान्त्वनयुतः। अतः सः एवं अनुभवति माधवेन मे अंगे करतलैव सान्द्रस्पर्शः करतलैव व्यापृतः। व्यापृतः इट हैज बीन लाइक व्यापारितः अथवा एम्प्लॉयड। अस्तु, अत्र अग्रे अग्रिम श्लोकत्रये अपि तथैव वसन्तः सर्वत्र has been personified। महाराजस्य सः अपि राजा, वसन्तः अपि ऋतुराजः। प्रियमित्रस्य एतां दशां सम्यक् अवगत्य यथा प्रियसखः आचरति तथैव वसन्तः अपि एतस्य नयनयोः श्रवणसुखम् अपि ददाति, स्पर्शसुखम् अपि ददाति। तेन यत् किमपि कर्तुं शक्यते तत्सर्वं करोति। प्रविश निर्वृतिलाभाय। निर्वृति इत्युक्ते सुखं, किञ्चित् सुखं भवति एतत् दृष्ट्वा, एतद् अनुभूय इति वदति, समाधानस्थितिम् इति। अत्र विदूषकः तस्य अवधानं
तत्र वसन्त वसन्तश्रीः वसन्तलक्ष्मीः तत्र देहि इति वदति। भो वयस्य भो मित्र अवधानेन तावत् दृष्टिं देहि। अवधानं किञ्चित् पे अटेन्शन् किञ्चित् अत्र दृष्टिं प्रसर। एतत् खलु भवन्तं विलोभयितु कामया प्रमदवनलक्ष्म्या युवतिवेषलज्जैत्रिकं वसन्तकुसुमनेपथ्यं गृहीतम्। प्रमदवनलक्ष्म्या प्रमदवनलक्ष्मी का तत्र माधवी वसन्तः माधवः वसन्तलक्ष्मीः वसन्तस्य सम्पत् श्रीः एषा प्रमदवनलक्ष्म्या किं कृतं युवतिवेषलज्जैत्रिकं वसन्तकुसुमनेपथ्यं। नेपथ्यं तद्दिने अपि उक्तवती। नेपथ्यं ग्रीन् रूम् अपि भवति। नेपथ्यं तद् प्रापर्टीस् वर्ड्स् आर् प्रापर्टी बेस्ड् इन् संस्कृत। अतः कदाचित् अर्थान्तरम् अपि ददाति। तत्र अर्थान्तरम् इत्युक्ते कुत्रचित् सम्बन्धः भवत्येव। अत्र वसन्तकुसुमनेपथ्यं नेपथ्यम् इस् वेषभूषणं। सो दिस् प्रमदवनलक्ष्मी युवतिवेषलज्जैत्रिकं वसन्तकुसुमनेपथ्यं। हौ हेस् शी ड्रेस्ड अप? युवतिवेषलज्जैत्रिकं, she surpasses the beauty of even the most beautiful maidens. तादृश वसन्तकुसुमनेपथ्यं. Her whole body has been adorned with beautiful flowers. एतत् खलु भवन्तं विलोभयितु कामया। किमर्थं सा वसन्तलक्ष्मीः एवं वेषभूषणम् अथवा अलङ्कारं धृतवती? महाराजं सन्तोषयितुं। विलोभयितुम् अत्र विलोभनम् इत्युक्ते टु एन्टीस् आर् टु अट्राक्ट्। तस्य मनः अत्यन्त खेदेन अथवा विरह वेदनया वेदना सम्भूतम् अस्ति। अतः तत् किञ्चित् अन्यत्र तस्य मनः अन्यत्र आकर्षितुम् एवं कृतवती इति वदति विदूषकः। ननु विस्मयादवलोकयामि। सः वदति आं सत्यं यद् भवता उक्तं तद् अतीव सत्यम्। अहमपि अत्यन्त आश्चर्येण एतत् सर्वं पश्यन् अस्मि। रक्ताशोकरुचा विशेषितगुणो बिम्बाधरालक्तकः प्रत्याख्यातविशेषकं कुरबकं श्यामावदातारुणम् आक्रान्ता तिलकक्रियापि तिलकैर्लीनाद्विरेपाञ्जनैः सावज्ञेव मुखप्रसादनविधौ श्रीर्माधवी योषिताम्। संग्रहेण वदामि चेत् उपरि विदूषकेन यदुक्तं तदेव अत्रापि महाराजस्य आशयः अपि स एव। यथा युवतयः अपि वसन्तलक्ष्म्याः वेषभूषणं दृष्ट्वा लज्जिताः भवन्ति, तथा अस्ति इति। किन्तु तत्र इतोपि विशेष वैशिष्ट्यम् अस्ति। पुनः एकवारं पठामि। रक्ताशोकरुचा विशेषितगुणो बिम्बाधरालक्तकः प्रत्याख्यातविशेषकं कुरबकं श्यामावदातारुणम् आक्रान्ता तिलकक्रियापि तिलकैर्लीनद्विरेफाञ्जनैः सावज्ञेव मुखप्रसादनविधौ श्रीर्माधवी योषिताम्। अस्मिन् श्लोके कालिदासस्य महिलानां प्रसाधन मेकअप किट भवति खलु स्त्रीणां। तत्र किं किं भवति, किं कुत्र उपयुज्यते, किमर्थम्, एतत् सर्वं एतत् ज्ञानं सुष्ठु। यूजुअली men are more knowledgeable about these things than women, I think. केवलम् अन्यथा न चिन्तयन्तु। अत्र अन्वयं वदामि। बिम्बाधरालक्तकः रक्ताशोकरुचा विशेषितगुणः, तद् एकवाक्यं भवति। अत्र शार्दूलविक्रीडितवृत्तम्।
बिम्बाधरालक्तकः रक्ताशोकरुचा विशेषितगुणः गुणो इत्युक्ते गुणः विसर्गस्य द्वितीयपदे श्यामावदातारुणं तत्र श्याम अवदात अरुणम् एवं पदत्रयम् अस्ति भिन्नभिन्नवर्णानां नामानि श्याम अवदात अरुणम् श्यामावदातारुणं कुरबकं प्रत्याख्यातविशेषकं तत् द्वितीयवाक्यम् एकैकवाक्यमपि एकैकवर्णनं करोति तृतीयपदे लीन द्विरेफाञ्जनैः लीनद्विरेफाञ्जनैः तद् लीन इत्येव स्वीकर्तुं शक्यते लीनद्विरेफाञ्जनैः तिलकैः तिलकक्रिया अपि आक्रान्ता लीनद्विरेफाञ्जनैः तिलकैः तिलकक्रिया अपि आक्रान्ता माधवी श्रीः योषितां मुखप्रसादनविधौ सावज्ञा इव माधवी श्रीः योषितां मुखप्रसादनविधौ सावज्ञा इव प्रथम अत्र अनन्तरम् अन्यदेकं विशेषितगुणः प्रत्याख्यातः आक्रान्ता आक्रान्ता तत्र एतत् क्रिया इति अस्ति खलु तिलकक्रिया इति अतः आक्रान्ता इति अस्ति नो चेत् आक्रान्तः तत् विशेषणं पदत्रयमपि दो slightly they vary in their meaning they all almost they tell the meaning that it has excelled or surpassed or it has put aside तादृशार्थमेव पादत्रयेपि तथैव अनन्तरं सावज्ञा अवज्ञा इत्युक्ते अपि अनादरः सावज्ञा चतुर्षु पादेषु अपि माधवी श्रीः वसन्तलक्ष्म्याः सौन्दर्यं कथं योषितां स्त्रीणामपि सौन्दर्यम् अतिशयेन अतिशेते अतिशयेन अस्ति इति व्यञ्जयति अस्तु एकैकं प्रथमम् आङ्ग्लानुवादं पठामि अनन्तरं पश्यामः पुनः प्रायः एवं करोमि चेत् सुलभं प्रत्येकस्य पदस्य अर्थः स्पष्टं भवति इति धिया एवं कुर्वती अस्मि यदि आङ्ग्लानुवादः न अस्य आवश्यकता नास्ति सूचयन्तु स्थगयामि केवलं संस्कृतभाषया एव वदामि न अहं कदाचित् यतः तात्पर्यं सर्वैः अवगम्यते एकैकस्य पदस्य संस्कृतज्ञाः भवन्तः अतः एकवारं तात्पर्यं श्रुत्वा अनन्तरं पुनः श्लोकं गच्छामः चेत् स्पष्टम् इतोपि स्पष्टं भवति इति सो अत्र रक्ताशोक आङ्ग्लानुवादं पठामि the variety with the red blooms is especially the red dye and the bimba like lip is surpassed in excellence by the splendor of the red ashoka पुनः पठामि तत्र रक्ताशोक इति प्रथमं पठितवती the red dye and the bimba like lip is surpassed in excellence by the splendor of the red ashoka tat prathama padasya the kurabaka flower darkish white and red different hues are there of course throws into the background the painting on the face that is the second line while the ornamental mark on the forehead is transcended by the tilaka flowers dotted with collyrium collyrium is kajal in the form of bees vernal beauty seems thus to treat with contempt atraiva savagnya iti uktavati kala anadara iti
Vernal beauty, vernal is that of the beauty of the spring, seems thus to treat with contempt, that means not caring for, the way in which women decorate their faces. अत्र तात्पर्यं वदामि चेत् the idea here is all these blossoms, Raktashoka, Kurabaka, Anantaram Tilaka Pushpani, all these excel to decorative beauty of the materials used for decorating their faces by ladies. मेकअप किट यदि भवतां समीपे अस्ति किं किम् अस्ति इति एकवारं चिन्तयन्तु तत्र लिपस्टिक भवति रोज भवति चीक रोज भवति एतत् काजल भवति तिलकं प्रायः तिलकं न इच्छामि चेत् चिन्ता मास्तु तिलकम् एवं सर्वं भवति अनन्तरं प्रायः अहं एतत् विवाह समये वङ्गदेशे तत्र दृष्टवती अत्र एवं कुर्वन्ति पूर्वम् अत्रापि किञ्चित् वधूनां विवाहसमये कुर्वन्ति स्म अत्र red white different colored dots usually two colored that will be something done with those colored dots so different and this concept of beauty kevalam idanintana सर्वम् अस्ति अस्माकं देशे न एवं न चिन्तयन्तु एतत् सर्वम् अन्यस्मात् देशात् आगतम् इति न सर्वम् अस्ति अस्माकं and even the perfumes if you read about the perfumery this thing तदेव सुगन्धशास्त्रं तदेव शास्त्ररूपेण एव अस्ति कस्मात् पुष्पात् किं कः सुगन्धः प्राप्यते which is very strong which is poisonous which is very soothing nowadays etat kutrachit Pondicherry kutrapi they give a sachet of dried this thing you put it in water and aromatherapy something that is called sarvam asit idanin vayam tu न जानीमः तावदेव रागः अत्र रागः नख रागः the nail polish everything you name it that is there in our अमरकोशे मनुष्यवर्गे भिन्न भिन्न प्रसाधनानां नामानि तत् सर्वम् एकत्र नास्ति तद् अन्वेषणं करणीयं किम् अस्ति अनन्तरं विविध आभरणानि कुत्र किम् आभरणम् अत्र एतत् सर्वं यत्र यत्र आभरणं धारयामः तत् सर्वं तस्य उल्लेखः अस्ति तत्र अत्र प्रथमपादे किम् अस्ति बिम्बाधरालक्तकः रक्ताशोकरुचा विशेषितगुणः the whole Pramadavana has been everywhere Maharajah किं पश्यति the trees are with various colored flowers it's very beautiful this many especially in other countries and if you go there and visit you see some 25 hundreds of colors trees bearing flowers full like almost decked as if some bouquets have been kept atra sampurna drishyam tatha asti नयनयोः पुरतः तादृशं दृश्यम् एवं कुर्वन्तु तथा in yoga they say visualize this as if you are wandering in a beautiful garden तथा कालिदासस्य एतादृश श्लोक पठन समये नेत्रे एवं निमीलयित्वा अनन्तरं तस् निमील्य तद्विषये तस्य स्वप्नलोके गच्छन्तु बिम्बाधरालक्तः विशेषित गुणः रक्ताशोक this red is always it's a bit tempting the raktashoka rucha is kantya raktashoka vrikshasya raktavarna pushpaihi bimbadhara laktakah bimba adhara is usually this is the lower lip is adhara this is oshta
इत्युक्ते अधर इति एतत् अधरं मधुरम् इति तत्र कृष्णाष्टके वयं श्रुतवन्तः कृष्णस्य अधरं मधुरम् इति bimba usually the lips are compared to bimba fruit bimba is in Kannada we call it as tonde hannu I don't know the English name okay astu usually that is compared with that when you slit it open it has a very deep red when it is ripened that has that color so bimbadhara alaktakaha alakta is the color that is used on the lips even that alta that for even feet they decorate with that I think that's a plant extract everything you usually in those days even for painting we have heard this Madhubani and even in Madhya Pradesh so many places they everywhere wherever this painting kalamkari chittara what is that patachitra for all this they used to even now very traditional people they don't go for synthetic colors they take the plant extract and that is how they make the tie and dye for everything they use this even for decorating this was used bimbadara laktakaha विशेषित गुणः इत्युक्ते तस्य गुणः अतिशयेन अतिशयितः इत्युक्ते रक्ताशोकस्य वर्णः बिम्बाधरालक्तकं विशेषित गुणः it has surpassed or excelled अनन्तरं श्याम अवदात अरुणं कुरबकं this kurabaka flowers how are they are of different colors shyama slightly maybe grayish blue in color avadata is shweta aruna is slightly not rakta ashoka not that blood red maybe near to orange color aruna varna kurabaka pushpani Pratyakhyata Visheshakam. Visheshaka is the special decoration usually darts or some different designs that are done on the face. This you have to and even tribals they decorate their faces like this and dancers they do like this on special occasions even normal human beings they do all this if you do it in a crude way we call it as the tribal this thing otherwise if it is done very delicately even urban decoration can be done like that pratyakhyātam ityukte sarvatra aham uktavati tiraskritah iti pratyakhyata it has been warded up there is no need for this pratyakhyāpanam ityukte tatha tiraskritam kurabaka pushpanam saundaryam shyama shveta patala aruna iti kinchit patala pink and or orange you can take it any way kurabaka pushpani kim tat katham asti visheshakam pratyakyatam yad visheshakam iti yad shungarah kriyate tam api atishete ityukte alankarah tiraskritah kurabaka pushpaihi tritiya pade Leena Dvirefanjanaihi Tilakaihi. Tilaka is the name of a tree, Tilaka Pushpamiti. So, first is Rakta Shoka Pushpani, Dvitiya Pade Kurabaka Pushpani, Tritiya Pade Tilaka Pushpani. Tilakaihi Leena Dvirefanjanaihi. Dvirefa, Brahmarasya Dvirefa iti padamasti. Dvirefa, Refa iti Rakara iti Navadamaha. Samskrita Bhashayam रेफा र इति वक्तुं रेफा इदानीं z इति न वद z इति वदन्ति खलु आङ्ग्लभाषया दट् लास्ट् आल्फबेट् तथा रेफा इति द्विरेफा भ्रमरा भ्र आरम्भे र रेफा अस्ति अन्तेपि रेफा अस्ति अतः तस्य नाम द्विरेफा इत्यपि अस्ति भ्रमराः तिलकपुष्पैः आकृष्टाः अतः कथं ते सन्ति पुष्पम् एवं सन्ति पुष्पं परितः एते भ्रमराः एवं गुञ्जन्ति तेन किं भवति
सर्वं यथा एका सुन्दर स्त्री अस्ति तस्याः नयनस्य अंजनं that kajal that usually we use तथा अस्ति तिलकक्रिया अपि आक्रान्ता usually the bindi etadapi binduvat that tilakam usually it's like in the shape of earlier different styles of course are used tilakam binduvat yatha jala bindu if you have seen the droplet of water the tapering at the top and like the bottom will be like this tilaka kriya api akranta एतेन किं भवति मध्ये भिन्न भिन्न वर्णाः तद तं परितः भ्रमराः सन्ति तत् किञ्चित् तथा अंजनवत् अस्ति तिलकक्रिया अपि आक्रान्ता उल्लङ्घिता पुनः तिरस्कृता एवमेव अर्थं ददाति तात्पर्येण योषितां मुखप्रसादनविधौ योषितां स्त्रीणां नारीणां मुखप्रसादनविधौ प्रसादनम् इत्युक्ते that is all these decorative things the makeup प्रसादनम् इत्येव तस्य नाम मुखप्रसादनविधौ माधवी श्रीः सावज्ञा इव माधवी कथमस्ति वसन्तलक्ष्म्याः सौन्दर्यं स्त्रीणां मुखप्रसादनविधयः सन्ति खलु तस्य अनादरेण किं तस्य प्रकृति सौन्दर्यस्य पुरतः तद् अनन्त कृतक सौन्दर्य साधनानि कुत्र इति अनादरं यथा प्रकटयति तथा इति यदा अहं पुष्पाणि पश्यामि पुष्पस्य मृदुत्वम् अनन्तरं तस्य वर्ण गाढवर्णः तद्दृष्ट्वा very the closest resemblance of these flowers in texture and color can be given to this KSI silk sarees. ये कर्नाटके सन्ति ते तु एतस्य विशेषरूपेण तेषां प्रत्येकस्त्रीणां एकः स्वप्नः अस्ति मम समीपे ओरिजिनल KSIC that is a speciality of Karnataka. It is also called as Mysore silk. I'm not promoting any the sari or any this thing, but the feel, the touch, yada tasya shatikayah athava tad vastrasya sparsham kurmaha, very very soft, and even the process is very it's each many these silk threads are twisted and then that is made. It's of a very special texture. Anantaram varnaha api tathaiva tasya. Ataha pushpanam varnasya ativa sadrishyam tatra vayam drashtum shaknumaha. Ye atra agachanti kripaya tat pashyantu athava tat kritva tat sukham anubhavantu. Astu tarhi atra माधव श्रीः योषितां मुख प्रसादन विधौ सावज्ञा इव तात्पर्यं किम् इत्युक्ते वसन्तलक्ष्म्याः सौन्दर्यं स्त्रीणां यानि प्रसाधनानि आभूषणानि मुखसौन्दर्यार्थं मुखसौन्दर्यम् अधिकं कर्तुं यत् उपयोग येषाम् उपयोगः क्रियते तत्सर्वं वसन्तलक्ष्म्याः सौन्दर्यस्य पुरतः सर्वे तिरस्कृताः इति प्रायः अत्र स्पष्टता अस्ति इति मन्ये योषित इत्युक्ते स्त्री योषितां स्त्रीणाम् उभौ उद्यानशोभां निर्वर्णयतः द्वावपि तत्र उद्यानवनस्य सौन्दर्ये एव मग्नाः निर्वर्णयतः इति निर्वर्णयन्ति निर्वर्णयतः विवचने अस्ति they are very attentively observing उभौ विदूषकः तथा महाराजा उद्यानवनस्य सौन्दर्यं ते अवलोकयन्तः अनुभवन्तः स्तः ततः प्रविशति पर्युत्सुका मालविका अहं पूर्वमेव उक्तवती अस्मिन् तृतीयाङ्के it's a trifocal scene. That means on the stage we see three pairs. Ekatra vidushakah maharaja maharaja asti
अनन्तरं मालविका तस्याः सखी बकुलावलिका अस्ति, अग्रे पुनः इरावती तस्याः सखी अपि आगच्छति. This is a very rare of its kind, and later it's only Kalidasa who started this. Idanim द्वितीय दृश्यम दृश्यम इति न अस्माकं focus slowly moves towards this side. Malavika, the light focuses on her. Anabhignata hridayam bhartaram abhilashantyam. Anabhignana hridayam bhartaram abhilashantya atmanopi tavallajje. कुतो विभवः स्निग्धजनस्य वृत्तान्तम् आख्यातुं न जाने अपरिहार गुर्वीं वेदनां कियन्तं कालं मदनो मां नेष्यतीति. कतिचित् पदानि गत्वा क्वनु प्रस्थितास्मि पुनः विचिन्त्य अग्रे वदति. अनभिज्ञात हृदयं भर्तारम् अभिलषन्त्या आत्मनोपि तावल्लज्जे. स्वगतं मालविका सा स्वयं आत्मानम् उद्दिश्य वदति, किन्तु तद् अस्माभिः श्रोतुं शक्यते. तथैव खलु चलच्चित्रेषु तथैव यत् तेषां मनसि अस्ति ते उच्चैः एव वदन्ति, किन्तु अन्ये सर्वे न शृण्वन्ति. तथा अस्ति. वयं तु श्रुत्वा ओहो एवम् अस्ति एतस्याः मनसि इति ज्ञातुं शक्नुमः. अनभिज्ञात हृदयं भर्तारं. भर्ता कः अत्र? महाराजः, अग्निमित्रः. तस्य हृदये किम् अस्ति? अनभिज्ञात हृदयम् इत्युक्ते तस्य हृद्गतं भावम् अहं तु न जाने. अहं तस्य विषये अहं तु प्रीतियुता अस्मि, किन्तु तस्य मनसि किम् अस्ति इति न जानामि. अभिलषन्त्या तं भर्तारं महाराजम् इच्छन्त्या आत्मनः अपि तावल्लज्जे. मम विषये मम एव लज्जा. किमर्थम् एवं कृतवती इति. लज्जा इत्युक्ते अत्र किं भवत्याः एतत् योग्यं वा एतत् कार्यम् एवं यथा तद् गिल्ट् आर् एतत् उचितं न इति यदा मनः तथा वदति, अतः सा वदति स्वहृदयादपि लज्जाम् अनुभवामि, यतः महाराजस्य मनसि यदस्ति तद् अहं न जाने. किमर्थं तथा वदति? अहमेव मम विषये यदा लज्जाम् अनुभवामि, कुतो विभवः स्निग्धजनस्य वृत्तान्तम् आख्यातुं. तत्र अन्यपाठान्तरे स्निग्धजनस्य सखीजनस्य इमम् इत्यपि अस्ति. विभवः, कुतो विभवः स्निग्धजनस्य सखीजनस्य इमम् आख्यातुम् इति अस्ति. तद् नास्ति चेदपि चिन्ता नास्ति. कुतः विभवः? विभवः इत्युक्ते सामर्थ्यं. यदा अहमेव लज्जां मनसि एव मम मनसि एव लज्जा अस्ति, मम विषये एव तथा अस्ति. स्निग्धजनस्य, इदानीं स्निग्ध इत्युक्ते स्नेह. मम अत्यन्त प्रियसखी बकुलावलिका अस्ति. कथं वा तया सह अहं वृत्तान्तम् आख्यातुं शक्नोमि इति. सा किं चिन्तयति? मम एव एवम् अस्ति, मम मनसि एवं लज्जा, एतद् न करणीयम् आसीत् इति. पुनः सा किं चिन्तयेत् इति मालविका स्वमनसि चिन्तयति. न जाने अपरिहार गुर्वीं वेदनाम्. अपरिहार एतत् कथमस्ति? सोढुम् अतीव कष्टकरमस्ति. गुर्वी इत्युक्ते इट्स् दुस्सहः, दुस्सहा पीडा. वेदनाम् इत्युक्ते सा अपि विरहवेदनया पीडिता अस्ति. न जाने कियन्तं कालं मदनः मां नेष्यतीति. कदा एतस्याः परिहारः भवति? कदा वा अहं महाराजं पुनः पश्यामि, मम प्रीतिं निवेदयामि? एतत् सर्वम् एवं कियन्तं कालं मदनः मां नेष्यति इति वाक्येन तस्याः मनसि अपि महाराजस्य विषये प्रीतिः अस्ति. सा तत् कथं वा निवेदयितुम् इच्छति. तस्य अवसरः कदा वा कल्प्यते, अनन्तरं तद् भवति वा न वा,
मम एवमेव विरह वेदनया एव प्राणत्यागः अपि भवति वा, एवं विविधचिन्ताः तस्याः। कतिचित् पदानि गत्वा सा किं प्रमदवनम् आगतवती। आगत्य इदानीं मनः कुत्रचित् अस्ति, तत्र नास्ति एव। सा किमपि कार्यार्थं प्रमदवनम् आगतवती। तद् विस्मृत्य स्वविषये एव चिन्तयन्ती आसीत्। अतः कतिचित् पदानि गत्वा क्वनु प्रस्थितास्मि, कुत्र गच्छन्ती अस्मि अहं, मम कार्यं किं, कुत्र गच्छन्ती अस्मि इति विचिन्त्य किञ्चित् आलोचयित्वा आम् सन्दिष्टास्मि देव्या धारिण्या सन्दिष्टास्मि अहं। तदा स्मरति पुनः मम कार्यं किम् इति स्मृत्वा सा देव्या सन्दिष्टास्मि, धारिण्या अहम् आज्ञापिता अस्मि। गौतम चापला दोला परिभ्रष्टा न दिस इज डायरेक्ट स्पीच अकेले। संस्कृत भाषायाम् अन्यदेकं वैशिष्ट्यम् अस्ति, एक्सेप्ट फॉर दिस फुल स्टॉप, क्षम्यताम्, एतत् पूर्णविरामचिह्नः एवम् अस्ति खलु, एका रेखा एवम्। अदर देन दिस usually there is no need for any other signs like comma or inverted comma or any such this thing. Even if it is in direct speech, vakyam yada patamaha tena adharena eva etat avagantum shaknumaha. Kintu purvam bahupurvam mama guravaha Arayar Srirama Sharmanaha चिह्नलिपि कोश इति लघु पुस्तिकां लिखितवन्तः, प्रकटितवन्तः। लिखितवन्तः इत्युक्ते कुत्रचित् विषयान् संगृह्य, अहं पश्यामि तदस्ति चेत् तद्विषये अनन्तरं कदाचित् वदामि। चिह्नलिपि कोशः इत्येव अस्ति, तत्र एतादृशचिह्नानि भवन्ति। इदानीं किन्तु न तस्य उपयोगं न कुर्मः। अस्तु, अत्र विषयान्तरम् अभवत्। गौतम चापलात् अस्ति खलु एतत्, दिस् इस् अ डायरेक्ट स्पीच, सो यू शुड नो, इफ यू वांट यू कैन पुट इट अंडर कोटेशन मार्क्स। गौतम चापलात् दोला परिभ्रष्टा न शक्नोमि अहं चरणौ चालयितुं, त्वं तावत् अपनीय अशोकस्य त्वं तावत् तपनीय अशोकस्य दोहदं निर्वर्तय। यदि स पञ्चरात्राभ्यन्तरे कुसुमं दर्शयति तदा अहम् अभिलाषपूर्वकं प्रसादं दास्यामि इति केवलम् एकेन पदेन you can make out that it is a direct speech of somebody. इदानीं देव्या धारिण्याः वचनानि किमुक्तवती सा गौतम चापलात्। चापला इस् केर्लेस्नेस्। अत्र केवलम् अत्र तस्य प्रस्तावः कृतः। इदानीं धारिण्याः पादरुजा इत्युक्ते she has been wounded. तस्याः पादे वेदना अस्ति, maybe it's a sprain or it can be a muscle pull, something has happened to her, though not very serious. She is not able to walk as she was doing earlier. And katham etat jatam Gautama Chapala dola paribrashta. Because of his carelessness, maybe she had a fall from the swing. Katham jatam iti Kalidasah na vadati. Prayah tadapi tasya upayah eva. Prayah kim tasya eva karyam etat sarvam upayah eva. Kintu saha yatha karoti tad he cannot push her from the swing or he cannot take that liberty. As if it has accidentally happened. Tata saha ativa chaturaha ataha prayah tatha kritavan asti. Maharagni Malavikam uddishya tadvadati. Gautama Chapalat
दोला परिभ्रष्टा, परिभ्रष्टा इत्युक्ते ततः पतिता इति एव। न शक्नोमि अहं चरणौ चालयितुं। सरुजौ मे चरणौ, पाठान्तरे तथा अस्ति, सरुजौ मे चरणौ, मम पादौ पीडितौ अथवा वेदनाग्रस्तौ एवं भवति। न शक्नोमि अहं चरणौ चालयितुं। त्वम् इत्युक्ते मालविकामुद्दिश्य वदति, तावत् तपनीय अशोकस्य, तपनीय अशोक इत्युक्ते रक्त अशोक, उक्तवती नील रक्त एवं तत्र अशोके सुवर्ण अशोक तदपि अस्ति। तपनीय अशोक, तपनीय itself has two, maybe that golden hue, reddish, usually it is a red color when it is very in flowers, you can see the golden dust on that. So because of that it is Swarna Ashoka, maybe that is also a possibility. Tapaniya Ashokasya dohadam nivartaya, dohada vishaye vayam tu patitavantah, ataha Tapaniya Ashokah itopi na pallavitah na pushpitah, ataha tasya dohada karyam karaniyam त्वमेव निवर्तय, त्वमेव तत् कार्यं कुरु। यदि सः, कः तपनीय अशोकः, पञ्चरात्राभ्यन्तरे, पञ्चदिनेषु, पञ्चरात्रमिति पञ्चानां रात्रीणां समाहारः, तत्र पञ्चरात्राभ्यन्तरे वितिन् 5 nights, 5 nights इत्युक्ते पञ्चदिनेषु कुसुमं दर्शयति। यदि कुसुमितः, कुसुमैः आवृतः, तत्र कुसुमानि भवन्ति, तदा अहं किमपि उक्तवती महाराज्ञी। अतः एतस्याः तावत् पर्यन्तम् उक्त्वा अन्तरा निश्वस्य, तस्याः मनसि एव the words which she spoke, immediately they bring so many thoughts to her, whether this will happen, my marriage with सा मालविका तु जानाति, सा अग्निमित्रस्य आस्थानम्, अग्निमित्रस्य राज्यम् आगतवती अस्ति इति। अतः पूर्वमेव सङ्कल्पितं तयोः विवाहः, तत् सम्भवति वा, अहम् एवं दासीरूपेण एव अथवा तस्याः धारिण्याः सेवां कृत्वा एव मम सम्पूर्ण आयुः एवमेव गच्छति वा, तस्याः बहुविधचिन्ताः। अतः निश्वस्य दीर्घं, like sighed, with that अभिलाषपूरकं प्रसादं दास्यामि। सा किम् उक्तवती अस्ति धारिणी देवी, यदि पञ्चरात्राभ्यन्तरे, पञ्चरात्रिषु अशोक, तपनीय अशोकः कुसुमितः भवति, तदा भवती यत् पृच्छति भवत्याः अभिलाषपूरणं भवति, प्रसादं दास्यामि, तव अभिलाषम् अहं पूरयिष्यामि इति सा वचनं दत्तवती। तावन् नियोगभूमिं प्रथमं गता भवामि। नियोगभूमि इत्युक्ते यत्र इदानीं दोहदकार्यं करणीयमस्ति इत्युक्ते दोहदपूरणकार्यं। नियोग इस् the place which has been selected. प्रथमं गता भवामि। यावदनुपदम् इत्युक्ते किञ्चित् इदानीं शीघ्रमेव मम चरणालङ्कारहस्तया बकुलावलिकया आगन्तव्यं परिदेविष्ये तावद् विश्रब्दं मुहूर्तकम्। स किं चिन्तयति, किञ्चित् तत्र गच्छामि, तत्रैव तस्याः प्रतीक्षां करोमि यावत् सा आगच्छति। किं कर्तुम् आगच्छति बकुलावलिका, चरणालङ्कारहस्तया, सा प्रसाधनानि तत्सर्वम् अलङ्कारसामग्रीन् आनयति। बकुलावलिकायाः आगन्तव्यं तावत् मुहूर्तकं विश्रब्दं परिदेवयिष्ये। मुहूर्तकं किञ्चित् कालं, विश्रब्दम् इत्युक्ते केनापि न लक्षिता भविष्यामि, like so that nobody will notice me. विश्रब्दं भविष्यामि, I will just without undisturbed, अहम् अत्रैव मुहूर्तकम् इत्युक्ते किञ्चित् कालम् अत्रैव उपविश्य मम मनसः व्याकुलतां व्यथां परिहरामि। अस्तु, किञ्चित् पश्यामः, अनन्तरं परिक्रामति।
अत्र पुनः अत्र दृश्यम् अत्र विदूषक महाराजयोः विदूषकः मालविकां दृष्टवान् अस्ति. इट्स् अ वेरी I think I want to explain this line. He said that he इति सः तु एवं हसति विदूषकः. सामान्यतया वयं दृष्टवन्तः अत्र हास्यकलाकाराः कथं बहु यदा बहु सन्तोषः भवति some word is there for that broad smile. He yam सीधुपानोद्वेजितस्य मत्स्यण्डिकोपनता. This really it makes us think. It is just one line of Kalidasa. How much of information he gives here. Atra prathamam tasya etad vadami. Vidushakah vadati. Here is the fine sugar, matsyandika, fine sugar, for one who is over intoxicated with liquor. Sidupanam ityukte tad madhyam, tad somarasa va, tatra bhinna rasaha santi. Sidupana udvejitasya sah gatamasti udbhrantaha. Asava ityapi, even this Ayurvedic asava, kadha, all these, the process by which it is made, with that etasya asava ityapi nama asti. Asava panena udvejitasya udbhrantasya matsyandikopanata. Matsyandika etasya upanata ityukte samipam anita iti. This matsyandika vishaye agrima kakshayam vadami. This, in some commentaries, this also means, but somehow I do not agree completely with that. Sidhupana is any intoxicating drink. Usually with that they will have some snacks, this cashew nuts, spiced this thing, something away and all. Vidushaka is telling as if you got the person who is intoxicated with alcoholic drinks, for him offering like a fish fry. Kintu tatra पश्यन्तु एतत् पदं मत्स्यण्डिका उपनता. किमपि मत्स्यखण्डा तथा नास्ति. एतस्य विषये अग्रिम अवधौ वदामि. यतः तत्र विशेषः अस्ति. प्रश्नान् दृष्ट्वा अनन्तरं. भगिनी एक मलयमारुत रागविषये सत्यं मलय रागानां तदेव संस्कृत भाषा इति वक्तुं न इच्छामि एव. संस्कृत वाङ्मये संगीतशास्त्रं स्वीकरोतु, तदेव महान् प्रपञ्चः. एकैक जन्मनि एकैकं किञ्चित् स्प्रष्टुमपि अस्माभिः न शक्यते. तत् सुभाषितम् अस्ति खलु, अनन्तपारं किल शब्दशास्त्रम् अल्पश्च आयुः बहवश्च विघ्नाः. अतः किं करणीयम् अस्माभिः? यत् सारभूतं तदुपासितव्यं. हंसो यथा क्षीरमिवाम्बुमद्यात् इति अस्ति. हंसपक्षिणः विशेषशक्तिः अस्ति. नीरक्षीरयोः मिश्रणं यदा दीयते तत् केवलं क्षीरस्य अंशं स्वीकरोति इति. तथैव कुर्मः चेत् किञ्चिद्वा भिन्नभिन्नशास्त्राणां स्पर्शः भवति. नो चेत् संगीतशास्त्रे रागाणां नामानि किमर्थं, कदा गातव्यं, तस्य वादी संवादी स्वराः के, कस्मिन् समये कस्य रागस्य, अनन्तरं संगीतं तथा मनोव्याधयः. एवं एकैक शास्त्रं स्वीकुर्मः चेत् तदेव महा सागरवत् अस्ति. तादृश अनेक सागराणां संगमः संस्कृतवाङ्मयः. अतः यत् bhavantah jananti, everybody definitely here you can relate it to the field of your choice, and that is how you can enjoy more.
सङ्गीतस्य विषयः अस्ति. If you are well versed in botany, biochemistry and all that, you can enjoy that. You can actually explore or find out more and more things. या भगिनी मैसूर सिल्क शाटिका धृता इति प्रायः भवती सम्यक् एतत् अनुभूतवती. अस्तु, तदेव कालिदासस्य काव्यस्य वैशिष्ट्यमेव तथा अस्ति. केवलम् अत्र पश्यामः, इदानीं तु बहु चलच्चित्राणि सन्ति. अत्र एकः नायकः अस्ति, तस्य नायिका एका अस्ति पट्टमहिषी, अनन्तरम् अन्यां लघुवयस्कां सः इच्छति, तादृशकथाः. अनन्तरं तत्रापि कालिदासः एव प्रथमः. That is one special point, because we have seen umpteen movies which have this love triangle, either two heroes and one heroine. He turns out to be a villain. All that we have seen. Just if you take the story of Agnimitra, Dharini, Iravati, Malavika, atra tatha kim alaukikam iti kimapi nasti. किन्तु तद्विषयेपि कालिदासः प्रथमः. तत्तु तत्र क्रेडिट् दातव्यमेव तस्मै. किन्तु एतादृश सूक्ष्मांशाः, तद् नाट्यशास्त्रविषये वा भवतु, गुरुशिष्ययोः गुरोः गुणाः कीदृशाः भवितव्याः इति वा, अग्रे पुनः अथवा प्रकृतिसौन्दर्यस्य वर्णनं वा भवतु, in everything Kalidasa is of course Valmiki, Vyasa, he has taken has been inspired by them. किन्तु तस्य शैली तथा अस्ति. तत्र विषयाः एवमेव एकस्मिन् वाक्ये किमपि वदति, तस्य अर्थम् अन्विष्य गच्छामः चेत् तस्य अर्थव्याप्तिः बहुधा भवति. अतः एवम् आस्वाद्य गच्छामः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शान्तिः. धन्यवादाः. शुभरात्रिः. मारुतः ह्रस्व. तत्र अवग्रहचिह्नः आवश्यकः एव इति निर्बन्धः नास्ति. तत्र जाने अपरिहार तत् विना अपि वक्तुं शक्यते. तत्र विस्रब्ध इज विदाउट एनी डिस्टर्बेंस. विस्रब्धम् इति अस्ति. विस्रब्धम् इत्युक्ते निश्शङ्कः तथापि भवति. केनापि not noticed by anybody, undisturbed तथा भवति अर्थः. अस्तु, समापयामः. शुभरात्रिः.